वंदनीयेभ्यो वंदनानि सन्तु। प्रसंगतो निवेद्यते यत् केंद्रीय संस्कृत विश्वविद्यालयीय अभ्यर्थी परीक्षा संस्थया अंतः साक्षात्कारात् प्राग् दृश्य श्रव्योभय विशिष्टस्य नियतावधेर व्याख्यानस्य प्रस्तुतये निर्दिष्टोऽहम् अभ्यर्थी श्रीनिवास पाण्डेयः। आर्षवाङ्मये पर्यावरण संरक्षणम् इति विषयमादाय प्रमाणपुष्पम् एतदेव वस्तु यथामति प्रस्तौमि। भूमिवायुजलव्योम वह्नीन्द्वर्क्वात्ममूर्तये पर्यावरणमूलाय शिवाय महसे नमः। सविनयं निवेद्यते यत् व्याकरणशास्त्रमवलम्ब्य मया अनुसन्धानान्तमध्ययनं समपादि। ततः पुराणेतिहासाध्ययनमपि व्यक्तिगतछात्ररूपेण मया कृतं। तत्प्रसङ्गे मया व्यलोकि यत् पुराणेतिहासयोः आधुनिकविज्ञानानाम् अपि महान् विमर्शः समभूत्। तेषु विज्ञानेषु पर्यावरणविज्ञानमपि तत्र भूयसा विमृष्टं वीक्ष्यते। मया अत्र प्रासङ्गिकत्वेन स एव विषयः संक्षेपेण प्रस्तूयते यत् पर्यावरण संरक्षणं सूचयति। सम्प्रति वैश्विक विचार्यरूपेण अपि अयमेव विषयः प्रतिष्ठितो दृश्यते। एतत् पर्यावरणम् आवरणात्मकम् आवरणीयात्मकं चेति द्विविधम् अस्ति। तस्मादेव आधुनिकाः पर्यावरणविदः जैविकम् अजैविकं च पर्यावरणं प्रतिपादयन्ति। अजैविकपर्यावरणस्य घटकेषु पुराणे हि पंचमहाभूतानि गृहीतानि। पंचमहाभूतानि तावत् पृथिवी, जलं, तेजः, वायुः, आकाशः इति सन्ति। स्वेदज, अंडज, उद्भिज्ज, जरायुज नामधेयास्तेषा चतुर्विधा या सृष्टिः तज्जैविकं पर्यावरणम्। समग्रमपि आर्षवाङ्मयं पुराणेतिहासादिरूपं तन्त्रागमादिरूपं च जैविकम् अजैविकं च पर्यावरणं प्रति सद्भावसम्पन्नमस्ति। पुराणानां तु स्पष्टतमा एषा स्थापना अस्ति यत् इदम् उभयविधं पर्यावरणं विश्वात्मनः स्थूलं स्वरूपमस्ति, यथा श्रीमद्भागवते प्रतिपादितम् अपि। भूद्वीपवर्षसरिदद्रिनभः समुद्र पातालदिङ्नरकभागणलोकसंस्था गीता मया तव नृपाद्भुतमीश्वरस्य स्थूलं वपुः सकलजीवनिकाय धाम। अर्थात यत् पृथिव्यादि नरक समाप्त्यन्तं प्रपंच जातमस्ति तत्सर्वं विश्वात्मनः स्थूलं शरीरमस्ति। परमात्मनः इदं स्थूलं शरीरं मनुष्यैः अनिवार्यतया संरक्षणीयं समादरणीयं चेति इत्यपि आदिशति श्रीमद्भागवतकारः। खं वायुमग्निं सलिलं महीं च ज्योतींषि सत्त्वानि दिशो द्रुमादीन् सरित्समुद्रांश्च हरेः शरीरं यत्किञ्च भूतं प्रणमेदनन्यः। एवमेव परमाराध्यस्य भगवतो देवाधिदेवस्य शङ्करस्य अष्टमूर्तयोऽपि पर्यावरणविद्भिः न कथञ्चिदपि विस्मरणीयाः सन्ति। याः जैविकपर्यावरणस्य दिव्याः प्रतिनिधयः समष्टिभूताः वा सन्ति। अथ च एतासां पूजनं संरक्षणं च साक्षात् विश्वरूपिणः ईश्वरस्यैव पूजनं रक्षणं चास्ति। पर्यावरणीयतत्त्वेषु प्रथमं स्थूलं च तत्त्वं पृथिवी अस्ति। हरिवंशपुराणे जगद्धात्र्याः पृथिव्याः विषये कथितम्। सेयं धात्री विधात्री च पावनी च वसुन्धरा चराचरस्य सर्वस्य प्रतिष्ठा योनिरेव च सर्वकामदुघादोग्ध्री सर्वसस्या प्ररोहिणी। एवमेव पृथिव्याः आश्रयेण किं वा पृथिवीम् अधिष्ठाय तिष्ठतां पर्वतानां
पृथिव्याः शिरारूपाणां नदीनां चापि संरक्षणं पर्यावरणरक्षायै समावश्यकमिति प्रतिपादयति कालिका पुराणकारः। पुराणस्यास्य 22 अध्याये नदीपर्वतानां चिदचिन्मयत्वं स्वीकृतं विद्यते। नद्यश्च पर्वताः सर्वे द्विस्वरूपाः स्वभावतः। तोयं नदीनां रूपं तु शरीरमपरं तथा स्थावरः पर्वतानां तु रूपं कायस्तथा परः। शुक्तीनामथ कम्बूनां यथैवान्तर्गता तनुः। आप्याय्यते स्थावरेण शरीरं पर्वतस्य तु तथा नदीनां तोयेन कायस्तु तोयेन आप्याय्यते सदा। तोयहानौ नदी दुःखं जायते सततं सुराः विशीर्णे स्थावरे दुःखं जायते गिरिकायजम्। अर्थात इमाः नद्याः एते च पर्वताः सर्वे दुःस्वरूपा भवन्ति। एकं स्थूलं स्वरूपम् एकम् अन्तःस्वरूपं च। अन्तःस्वरूपं तेषां तासाञ्च अंतरात्मा एव भवति। यदि स्थूलं स्वरूपं केनचित् जनेन भेद्यते अवरुध्यते वा तदा तासां च यन् अन्तःस्वरूपमस्ति तत् पीडितं भवति। नद्यः पर्वताश्चेति उभौ अपि भारतीय चिन्तने चिन्मयाः स्वीकृताः सन्ति। नास्ति एतेषु केवलं जडत्वम् अपितु व्यक्तदशायां जडत्वम् अस्ति, किन्तु अव्यक्तदशायाम् इमे चेतना अपि सन्ति। अद्य दुर्भाग्यतो लिप्सापरतन्त्रैः शासनैः जनैश्च नद्यो मलिनीक्रियन्ते, पर्वताः निरन्तरं भेद्यन्ते। एतन्महदनर्थास्पदं व्यवहारः। पुराणेषु नदीनां विशुद्ध्यर्थं बहवः समावश्यकाः निर्देशाः वर्णिताः तथा जलप्रदूषकस्य जनस्य कृते कठोरदण्डस्य विधानमपि व्यवस्थापितम्। नदीषु मूत्रपुरीश विष अपस्कर प्रभृति पदार्थानां प्रक्षेपः दोषावहो भवति इति गरुडपुराणादि ग्रन्थानाम् अभिमतम् उपलभ्यते। मत्स्यपुराणे जलस्रोतसां वृक्षाणां च महत्त्वं सन्तानसदृशं भवति इति प्रतिपादितं। यथा उक्तमपि दशकूपसमावापि दशवापि समो हृदः दशहृदसमो समः पुत्रो दशपुत्रसमो द्रुमः। एवं प्रकारेण दशपुत्रसमो द्रुमः इति निगद्य पुराणे नानेन स्पष्टीकृतं यत् वृक्षाः कदापि छेद्या न भवन्ति। तेषां छेदनं केवलं यज्ञार्थमेव भवति, तच्चापि सविधि। विधिम् उपेक्ष्य तु यज्ञार्थमपि वृक्षच्छेदनं वर्जितम् एव शास्त्रकारैः। स्कन्दपुराणे एवमेव सप्तसन्तानानि वर्णितानि। तानि च कूपः, तडागः, उद्यानं, जलस्रोतांसि प्रपादीनि एवं विश्रामभवनं पथिकानां कृते धर्मशालादिरूपम्, अन्नसत्रं, स्वसन्ततिश्च। अथ च पद्मपुराणीय सृष्टिखण्डे वृक्षारोपणस्य भूयान् महिमा निरूपितः तथा तत्र आज्ञापितं यत् जलानां निकटे रम्ये रसानां क्रयविक्रये मार्गे जलाशये वृक्षान् रोपयेद् यो महाशयः। अर्थात यो हि जनः जलस्रोतसां समीपे क्रीडागृहेषु, पानगृहेषु, मार्गेषु, क्रयविक्रयक्षेत्रेषु, आपणेषु, औद्योगिकक्षेत्रेषु च वृक्षारोपणं करोति स तु वास्तविको महापुरुष एव अस्ति। एवं प्रकारेण पर्यावरणसंरक्षणार्थं वृक्षारोपणस्य महती आवश्यकता पुराणकारैः प्रतिपादिता।
वृक्षारोपणेन भूस्खलनप्रभृतयः या आपदः सन्ति तासां निवारणं सरलतया कर्तुं शक्यते। यथा वृक्षारोपणं महत्त्वपूर्णमस्ति तथैव दैनिक अग्निहोत्रादिरूपं हवनकर्मापि पुराणकारैः महत्त्वपूर्णं प्रतिपादितम्। यज्ञो हि सुवृष्ट्यादि संसाधन पुरस्सरं वायुप्रदूषण, जलप्रदूषण, भूमिप्रदूषण, कृमिकीटाद्युपद्रव प्रभृतीनां समस्यानां निवारणस्य असाधारणं साधनम् अस्ति। यज्ञस्य एष प्रभावो वैज्ञानिकैरपि अनुमोद्यते। पुराणैर्जैविक पर्यावरणस्य रक्षणार्थमपि एवमेव बहवः प्रकल्पाः सम्पादिताः। आधुनिकशोधैर्विज्ञायते यत् भूकम्परूपिण्याः महत्याः समस्यायाः विशिष्टं कारणं पशूनां वधोऽपि अस्ति। पशुवधः सम्प्रति भारतवर्षे क्वचित् शासनाज्ञया क्वचित् शासनाज्ञां विनैव प्रचलति। तत् निरङ्कुशं कर्म नितरां निवारणीयं प्रतिभाति। यतो हि पशुवधादिकर्मभिः पर्यावरणसम्बन्धिन्यः समस्याः सर्वथा सम्भवन्ति। पुराणैर्देवीनां देवानां च वाहनरूपेण पशुपक्षिणां रक्षणपोषणादेः समुचितः प्रबन्धो बहोः कालात् प्रागेव कृतः इति सर्वेपि जानन्त्येव। पुराणेषु गवां मातृवत् समादरः पदे पदे कृतो दृश्यते। महाभारतकृन्मतेन स्वस्थानां प्रसन्नानां च गवां श्वासो यावत् परिमाणं क्षेत्रं व्याप्नोति तावत् परिमाणं क्षेत्रं निरामयं निष्कल्मषं च जायते। अर्थात् पापतापानां तु हानिस्तु तत्र भवत्येव, कीटाणुप्रभृतीनाम् अपि समस्याः तत्र न भवन्ति। सम्प्रति समग्रेपि जगति वैश्विकतापनम् इति नामधेया अथवा अर्थात ग्लोबल वार्मिंग इत्याख्या एका समस्या प्रसरति। तया समस्या सर्वेपि जन्तवः पीडिताः सन्ति। एषा समस्या समग्रमपि जगतीतलम् उद्वेजयन्ती अवलोक्यते। तन्निवारणोपायरूपेण वृक्षारोपणं प्रशस्तं साधनम् अस्ति। वृक्षेष्वपि बटवृक्षः तत्कृते सर्वतोभावेन समावश्यकः उपायः अस्ति। बटवृक्षस्य संवर्धनं रोपणादिकं च ग्लोबल वार्मिंग इत्याख्यायाः समस्यायाः निवारणस्य पुराणसिद्धः उपायोऽस्ति। अथ च अश्वत्थवृक्षः परमोपकारी अस्ति। अत्र कः संदिग्धः स्यात्? अस्य प्राणवायुप्रदत्वम् अपवातग्राहकत्वं च विज्ञानमपि स्वीकरोति। एवं प्रकारेण अस्माभिः अवलोक्यते यत् पुराणेषु वर्णिताः पर्यावरणरक्षणोपायाः न केवलं धर्मदृशा एव अपितु विज्ञानदृशापि महत्त्वपूर्णाः अनुष्ठेयाश्च सन्ति इति वेदितव्यं। जयतु भारतं, जयतु संस्कृतम्।